Namaste, dear friends and readers. Today we will be chanting the Rudra Sahasranama Stotra from Bringiriti Samhita. Purvapitika Kailasachala Shringagre Ratna Simhasane Sthitam Parvatya Sahitam Devam Shivam Vedanta Varnitam कदाचित् भगवान् विष्णुः आगत्य परया मुदा तुष्टाव विविधैः स्तोत्रैः भगवन्तमुमापतिम् महादेव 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 दयानिधे भवानेव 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 गतिर्मम स्रष्टारोऽपि प्रजानां प्रबल भवभयाद्यं नमस्यन्ति देवाः यश्चित्ते सम्प्रविष्टोऽप्यवहितमनसां ध्यानयुक्तात्मनां च लोकानामादिदेवः स जयतु भगवान् श्रीभवानी समेतः बिभ्राणः सोमलेखामहिवलय वरं गाङ्गचन्द्रौ कपालम् नमः शिवाय साम्बाय सगणाय ससूनवे सनन्दिने सगङ्गाय सवृषाय नमो नमः स्वर्णासनाय सौम्याय शक्तिशूलधराय च नमो दिक्चर्मवस्त्राय ईशानाय नमो नमः ब्रह्मणे ब्रह्मदेहाय नमस्तत्पुरुषाय ते नमोऽन्धकविनाशाय अघोराय नमो नमः रुद्राय पञ्चवक्त्राय वामदेवाय ते नमः सर्वरोगविनाशाय सद्योजाताय ते नमः गिरिशाय सुदेहाय सुन्दराय नमो नमः भीमायोग्रस्वरूपाय विजयाय नमो नमः सुरासुराधिपतये अनन्ताय नमो नमः सूक्ष्माय वह्निहस्ताय वरखट्वाङ्गधारिणे शिवोत्तमाय भर्गाय विरूपाक्षाय ते नमः शान्ताय च तमोघ्नाय एकनेत्राय ते नमः वेधसे विश्वरूपाय एकरुद्राय ते नमः भक्तानुकम्पिनेत्यर्थं नमस्तेऽस्तु त्रिमूर्तये श्रीकण्ठाय नमस्तेऽस्तु रुद्राणां शतधारिणे पञ्चास्याय शुभास्याय नमस्तेऽस्तु शिखण्डिने एवं स्तुतो महादेवः प्राह गम्भीरया गिरा किं तवेष्टं मम पुरो वद विष्णो प्रियङ्कर इत्युक्तः कमलाक्षस्तु शिवं प्राह रमापतिः लोकानां रक्षणे तावद् नियुक्तो भवता ह्यहं तद्रक्षणे यथाशक्तो भवेयं च तथा कुरु असुराणां वधार्ताय बलं देहि वपुषु मे रुद्रनाम सहस्रं च तदर्थं वद मे प्रभो इति सम्प्रार्थितस्तेन माधवेन महेश्वरः प्रोवाच रुद्रनामानि तन्माहात्म्यस्य संग्रहम् अजैकपादहिर्बुध्न्यः त्वष्टा प्रोक्तस्तृतीयगः विश्वरूपहरश्चैव बहुरूपस्त्र्यम्बकः अपराजितः सप्तमश्च अष्टमश्च वृषाकपिः शम्भुः कपर्दी दशमः रैवत एकादश स्मृतः इत्येकादश रुद्राणां नामानि कथितानि ते जामातरमनाहूय
शिवं शान्तिं पिनाकिनं यज्ञमारब्धवान् दक्षः मामेकं च सतीपतिम् इति विज्ञाय संक्रुद्धः भगवान् सोमशेखरः प्रलयाग्निप्रभो रुद्रः सहस्रशिरसान्वितः द्विसहस्रकरो दीर्घः सकलायुधपाणिमान् अट्टहासकरो भीमः द्विसहस्राक्षि संयुतः महोग्रनर्तनाभिज्ञः सर्वसंहारताण्डवः दक्षाध्वरं नाशितवान् ततो देवाः पलायिताः अतः श्रीरुद्रदेवस्य पूजनात् सर्वदेवताः प्रीताश्च वरदानेयाः सुमुख्याश्च भवन्ति ताः तस्मात् त्वमपि देवेशं रुद्रं सम्पूजयाधुना तत्पूजनोपकाराय तन्नामानि वदामि ते शृणु त्वं श्रद्धयोपेतः तन्नामानि वराणि च इत्युक्त्वा भगवान् देवो विष्णवे प्रभविष्णवे रुद्रस्यारम्भमन्त्रोऽयं प्रणवः परिकीर्तितः ततो नमश्चेति परं भगवते च ततः परं रुद्रायेति ततः पश्चात् मन्त्रक्रम उदीरितः प्रत्यक्षरं नामशतं सहस्रं क्रमशो भवेत् रुद्रनाम्नां सहस्रं च उपदिश्यान्तर्धदे प्रभुः रुद्रनाम सहस्रं च उपदिश्यान्तर्धदे प्रभुः न्यासः अस्य श्रीरुद्रसहस्रनाम स्तोत्र महामन्त्रस्य भगवान् महादेव ऋषिः देवी गायत्री छन्दः सर्वसंहारकर्ता श्रीरुद्रो देवता श्रीं बीजं रुं शक्तिः द्रं कीलकं श्रीरुद्रप्रसादसिद्ध्यर्थे जपे विनियोगः अथ करन्यासः ॐ अंगुष्ठाभ्यां नमः नं तर्जनीभ्यां नमः मं मध्यमाभ्यां नमः भं अनामिकाभ्यां नमः गं कनिष्ठिकाभ्यां नमः वं करतलकरपृष्ठाभ्यां नमः तें हृदयाय नमः रुं शिरसे स्वाहा द्रां शिखायै वषट् यं कवचाय हुं ॐ नेत्रत्रयाय वौषट् श्रीं अस्त्राय फट् भूर्भुवस्वरों इति दिग्बन्धः ध्यानम् नेत्राणां द्विसहस्रकैः परिवृतम् अत्युग्रचर्माम्बरं हेमाभं गिरिशं सहस्रशिरसम् आमुक्तकेशान्वितं घण्टामण्डितपादपद्मयुगलं नागेन्द्रकुम्भोपरि तिष्ठन्तं द्विसहस्रहस्तमनिशं ध्यायामि रुद्रं परम् अथ पञ्चपूजा लं पृथिव्यात्मने गन्धं समर्पयामि हम् आकाशात्मने पुष्पाणि समर्पयामि यं वायव्यात्मने धूपमाघ्रापयामि रं वह्न्यात्मने दीपं दर्शयामि वं अमृतात्मने अमृतं निवेदयामि सं सर्वात्मने सर्वोपचारान् समर्पयामि सहस्रनामस्तोत्रपारायणसमाप्तौ अङ्गन्यासमात्रं कृत्वा ध्यात्वा दिग्विमोकं लमित्यादि पञ्चपूजां च कुर्यात्। अथ श्रीरुद्रसहस्रनामस्तोत्रम्। ॐ नमो भगवते रुद्राय। ॐ ऐं ह्रीं जपस्तुत्यः। ॐ नमः पदवाचकः। ओंकारकर्ता चोंकारवेत्ता चोंकारबोधकः।
ओंकारकंदरासिंहः ओंकारज्ञानवारिधिः ओंकारकंदाकुरिकः ओंकारवदनोज्ज्वलः ओंकारकाकुदश्चायम् ओंकारपदवाचकः ओंकारकुण्डसप्तार्चिः ओंकारबालकल्पकः ओंकारकोकमिहिरः ओंकारश्रीनिकेतनः ओंकारकण्ठश्चोंकारस्कन्धश्चोंकारदोर्युगः ओंकारचरणद्वन्द्वः ओंकारमणिपादुकः ओंकारचक्षुश्चोंकारश्रुतिश्चोंकारभ्रूयुगः ओंकारजपसुप्रीतः ओंकारैकपरायणः ओंकारदीर्घिकाहंसश्चोंकारजपतारकः ओंकारपदतत्त्वार्थः ओंकाराम्भोधिचन्द्रमाः ओंकारपीठमध्यस्थः ओंकारार्थप्रकाशकः ओंकारपूज्यश्चोंकारस्थितिश्चोंकारसुप्रभुः ओंकारपृष्ठश्चोंकारकटिश्चोंकारमध्यमः ओंकारपेटकमणिः ओंकाराभरणोज्ज्वलः ओंकारपञ्जरशुकः ओंकारार्णवमौक्तिकः ओंकारभद्रपीठस्थः ओंकारस्तुतविग्रहः ओंकारभानुकिरणः ओंकारकमलाकरः ओंकारमणिदीपार्चिः ओंकारवृषवाहनः ओंकारमयसर्वाङ्गः ओंकारगिरिजापतिः ओंकारमाकन्दविकः ओंकारादर्शबिम्बितः ओंकारमूर्तिश्चोंकारनिधिश्चोंकारसन्निभः ओंकारमूर्धा चोंकारभालश्चोंकारनासिकः ओंकारमण्डपावासः ओंकाराङ्गणदीपकः ओंकारमौलिश्चोंकारकेलिश्चोंकारवारिधिः ओंकारारण्यहिरणः ओंकारशशिशेखरः ओंकाराराममन्दारः ओंकारब्रह्मवित्तमः ओंकाररूपश्चोंकारवाच्य ओंकारचिन्तकः ओंकारोद्यानबर्ही च ओंकारशरदाम्बुदः ओंकारवक्षाश्चोंकारकुक्षिश्चोंकारपार्श्वकः ओंकारवेदोपनिषत् ओंकाराध्वरदीक्षितः ओंकारशेखरश्चैव तथा चोंकारविश्वकः ओंकारशक्तिश्चोंकारजानुश्चोंकारगुल्फकः ओंकारसारसर्वस्वः ओंकारस्तुमषट्पदः ओंकारसौधनिलयः ओंकारास्थाननर्तकः ओंकारहनुरेवायम् ओंकारवटुरीरितः ओंकारज्ञेय एवायम् तथा चोंकारपेशलः ओं नं बीजजपप्रीतः ओं यों बं मं स्वरूपकः ओं पदातीतवस्त्वंशः ओमित्येकाक्षरात् परः ओं पदेन च संस्तव्यः ओंकारध्येय एव च ओं यं बीजजपाराध्यः ओंकारनगराधिपः ओं वं तें बीजसुलभः ओं रुद्रां बीजतत्परः ओं शिवायेति संजप्यः ओं ह्रीं श्रीं बीजसाधकः नकाररूपो नादान्तो नारायणसमाश्रितः नगप्रवरमध्यस्थो नमस्कारप्रियो नटः नागेन्द्रभूषणो नागवाहनो नन्दिवाहनः नन्दिकेशसमाराध्यो नन्दनो नन्दिवर्धनः नरकक्लेशशमनो निमेषो निरुपद्रवः नरसिंहार्चितपदः नवनागनिषेवितः नवग्रहार्चितपदो नवसूत्रविधानवित् नवचन्दनलिप्ताङ्गो नवचन्द्रकलाधरः
नवनीतप्रियाहारो निपुणो निपुणप्रियः नवब्रह्मार्चितपदो नगेन्द्रतनया प्रियः नवभस्मविदिग्धाङ्गो नवबन्धविमोचकः नववस्त्रपरिधानो नवरत्नविभूषितः नवसिद्धसमाराध्यो नामरूपविवर्जितः नाकेशपूज्यो नादात्मा निर्लेपो निधनाधिपः नादप्रियो नदीभर्ता नरनारायणार्चितः नादबिन्दुकलातीतः नादबिन्दुकलात्मकः नादाकारो निराधारो निष्प्रभो नीतिवित्तमः नानाक्रतुविधानज्ञो नानाभीष्टवरप्रदः नामपारायणप्रीतो नानाशास्त्रविशारदः नारदादिसमाराध्यो नवदुर्गार्चनप्रियः निखिलागमसंसेव्यो निगमाचारतत्परः निचेरुर्निष्क्रियो नाथो निरीहो निधिरूपकः नित्यक्रुद्धो निरानन्दो निराभासो निरामयः नित्यानपायमहिमा नित्यबुद्धो निरङ्कुशः नित्योत्साहो नित्यनित्यो नित्यानन्दस्वरूपकः निरवद्यो निशुम्भग्नो नदीरूपो निरीश्वरः निर्मलो निर्गुणो नित्यो निरपायो निधिप्रदः निर्विकल्पो निर्गुणस्थो निषङ्गी नीललोहितः निष्कलङ्को निष्प्रपञ्चो निर्द्वन्द्वो निर्मलप्रभः निस्तुलो नीलचिकुरो निस्सङ्गो नित्यमङ्गलः नीपप्रियो नित्यपूर्णो नित्यमङ्गलविग्रहः नीलग्रीवो निरुपमो नित्यशुद्धो निरञ्जनः नैमित्तिकार्चनप्रीतो नवर्षिगणसेवितः नैमिषारण्यनिलयो नीलजीमूतनिस्वनः मकाररूपो मन्त्रात्मा मायातीतो महानिधिः मुकुटाङ्गदकेयूरकङ्कणादिपरिष्कृतः मणिमण्डपमध्यस्थो मृडानीपरिसेवितः मधुरो मधुरानाथो मीनाक्षी प्राणवल्लभः मनोन्मनो महेश्वासो मान्धातृनृपपूजितः मयस्करो मृडो मृग्यो मृगहस्तो मृगप्रियः मलयस्थो मन्दरस्थो मलयानिलसेवितः महाकायो महावक्त्रो महादंष्ट्रो महाहनुः महाकैलासनिलयो महाकारुण्यवारिधिः महागुणो महोत्साहो महामङ्गलविग्रहः महाजानुर्महाजङ्घो महापादो महानखः महाधारो महाधीरो मङ्गलो मङ्गलप्रदः महाधृतिर्महामेघः महामन्त्रो महाशनः महापापप्रशमनो मितभाषी मधुप्रदः महाबुद्धिर्महासिद्धिर्महायोगी महेश्वरः महाभिषेकसन्तुष्टो महाकालो महानटः महाभुजो महावक्षाः महाकुक्षिर्महाकटिः महाभूतिप्रदो मान्यो मुनिवृन्दनिषेवितः महावीरेन्द्रवरदो महालावण्यशेवधिः मातृमण्डलसंसेव्यः मन्त्रतन्त्रात्मको महान् माध्यन्दिनस्तवस्तुत्यो मखध्वंसी महेश्वरः मायाबीजजपप्रीतः माशान्नप्रीतमानसः मार्ताण्डभैरवाराध्यो मोक्षदो मोहिनीप्रियः मार्ताण्डमण्डलस्थश्च मन्दारकुसुमप्रियः मिथिलापुरसंस्थानो मिथिलापतिपूजितः मिथ्याजगदधिष्ठानो मिहिरो मेरुकार्मुकः मुद्गौदनप्रियो मित्रो मयोभूर्मन्त्रवित्तमः मूलाधारस्थितो
मुग्धो मणिपूरनिवासकः मृगाक्षो महिषारूढो महिषासुरमर्दनः मृगाङ्कशेखरो मृत्युञ्जयो मृत्युविनाशकः मेरुशृङ्गाग्रनिलयो महाशान्तो महीस्तुतः मौञ्जीबद्धश्च मघवान् महेशो मङ्गलप्रदः मञ्जुमञ्जीरचरणो मन्त्रिपूज्यो मदापहः मम्बीजजपसन्तुष्टः मायावी मारमर्दनः भक्तकल्पतरुर्भाग्यदाता भावार्थगोचरः भक्तचैतन्यनिलयो भाग्यारोग्यप्रदायकः भक्तप्रियो भक्तिगम्यो भक्तवश्यो भयापहः भक्तेष्टदाता भक्तार्तिभञ्जनो भक्तपोषकः भद्रदो भङ्गुरो भीष्मो भद्रकाली प्रियङ्करः भद्रपीठकृतावासो भुवन्तिर्भद्रवाहनः भवभीतिहरो भर्गो भार्गवो भारतीप्रियः भव्यो भवो भवानीशो भूतात्मा भूतभावनः भस्मासुरेष्टदो भूमा भर्ता भूसुरवन्दितः भागीरथी प्रियो भौमो भगीरथसमर्चितः भानुकोटिप्रतीकाशः भगनेत्रविदारणः भालनेत्राग्निसन्दग्धमन्मथो भूभृदाश्रयः भाषापतिस्तुतो भास्वान् भवहेतिर्भयङ्करः भास्करो भास्कराराध्यो भक्तचित्तापहारकः भीमकर्मा भीमवर्मा भूतिभूषणभूषितः भीमघण्टाकरो भण्डासुरविध्वंसनोत्सुकः बुम्भारवप्रियो भ्रूणहत्यापातकनाशनः भूतकृद्भूतभृद्भावो भीषणो भीतिनाशनः भूतव्रातपरित्राता भीताभयप्रदः भूताध्यक्षो भरद्वाजो भरद्वाजसमाश्रितः भूपतित्वप्रदो भीमो भैरवो भीमनिस्वनः भूभारोत्तरणो भृङ्गिरिटिसेव्यपदाम्बुजः भूमिदो भूतिदो भूतिर्भवारण्यकुटारकः भूर्भुवस्वः पतिः भूपो भिण्डिपालभृशुण्डिभृत् भूलोकवासी भूलोकनिवासी जनसेवितः भूसुराराधनप्रीतो भूसुरेष्टफलप्रदः भूसुरेड्यो भूसुरेशो भूतभेतालसेवितः भैरवाष्टकसंसेव्यो भैरवो भूमिजार्चितः भोगदो भोगभुग्भोग्यो भोगिभूषणभूषितः भोगमार्गप्रदो भोगी भोगिकुण्डलमण्डितः भोगमोक्षप्रदो भोक्ता भिक्षाचरणतत्परः गकाररूपो गणपो गुणातीतो गुहप्रियः गजचर्मपरिधानो गम्भीरो गाधिपूजितः गजाननप्रियो गौरीवल्लभो गिरिशो गुणः गणो गृत्सो गृत्सपतिर्गरुडाग्रजपूजितः गदाद्यायुधसम्पन्नो गन्धमाल्यविभूषितः गयाप्रयागनिलयो गुडाकेशप्रपूजितः गर्वातीतो गण्डपतिर्गणको गणगोचरः गायत्रीमन्त्रजनको गीयमानगुणो गुरुः गुणज्ञेयो गुणध्येयो गोप्ता गोदावरीप्रियः गुणाकरो गुणातीतो गुरुमण्डलसेवितः गुणाधारो गुणाध्यक्षो गर्वितो गानलोलुपः गुणत्रयात्मा गुह्यश्च गुणत्रयविभावितः गुरुध्यातपदद्वन्द्वो गिरीशो गुणगोचरः गुहावासो गुहाध्यक्षो गुणान्नप्रीतमानसः गूढगुल्पो गूढतनुर्गजारूढो गुणोज्ज्वलः गूढपादप्रियो गूढो गौडपादनिषेवितः गोत्राणतत्परो ग्रीष्मो गीष्पतिर्गोपतिस्तथा गोरोचनप्रियो गुप्तो
गोमातृपरिसेवितः गोविन्दवल्लभो गङ्गाजूटो गोविन्दपूजितः गोष्ठ्यो गृह्यो गुहान्तस्थो गह्वरेष्ठो गदान्तकृत् गोसवासक्तहृदयो गोप्रियो गोधनप्रदः गोहत्यादिप्रशमनो गोत्री गौरीमनोहरः गङ्गास्नानप्रियो गर्गो गङ्गास्नानफलप्रदः गन्धप्रियो गीतपादो ग्रामणीर्गहनो गिरिः गन्धर्वगानसुप्रीतो गन्धर्वाप्सरसां प्रियः गन्धर्वसेव्यो गन्धर्वो गन्धर्वकुलभूषणः गम्भीरजपसुप्रीतो गायत्रीजपतत्परः गम्भीरवाक्यो गगनसमरूपो गिरिप्रियः गम्भीरहृदयो गेयो गम्भीरो गर्वनाशनः गाङ्गेयाभरणप्रीतो गुणज्ञो गुणवान् गुहः वकाररूपो वरदो वागीशो वसुदो वसुः वज्रीवज्रप्रियो विष्णुः वीतरागो विरोचनः वन्द्यो वरेण्यो विश्वात्मा वरुणो वामनो वपुः वश्यो वंशकरो वात्यो वास्तव्यो वास्तुपो विधिः वाचामगोचरो वाग्मी वाचस्पत्यप्रदायकः वामदेवो वरारोहो विघ्नेशो विघ्ननाशनः वारिरूपो वायुरूपो वैरिवीर्यविदारणः विक्लबो विह्वलो व्यासो व्याससूत्रार्थगोचरः विप्रप्रियो विप्ररूपो विप्रक्षिप्रप्रसादकः विप्राराधनसन्तुष्टो विप्रेष्ठफलदायकः विभाकरस्तुतो वीरो विनायकनमस्कृतः विभुर्विभ्राजिततनुर्विरूपाक्षो विनायकः विरागिजनसंस्तुत्यो विरागी विगतस्पृहः विरिञ्चपूज्यो विक्रान्तो वदनत्रयसंयुतः विशृङ्खलो विविक्तस्थो विद्वान् वक्त्रचतुष्टयः विश्वप्रियो विश्वकर्ता वषट्कारप्रियो वरः विश्वमूर्तिर्विश्वकीर्तिर्विश्वव्यापी वियत्प्रभुः विश्वस्रष्टा विश्वगोप्ता विश्वभोक्ता विशेषवित् विष्णुप्रियो वियद्रूपो विराड्रूपो विभावसुः वीरगोष्ठीप्रियो वैद्यो वदनैकसमन्वितः वीरभद्रो वीरकर्ता वीर्यवान् वारणार्तिहृत् वृषाङ्को वृषभारूढो वृक्षेशो विन्ध्यमर्दनः वेदान्तवेद्यो वेदात्मा वदनद्वयशोभितः वज्रदंष्ट्रो वज्रनखो वन्दारुजनवत्सलः वन्द्यमानपदद्वन्द्वो वाक्यज्ञो वक्त्रपञ्चकः वम्बीजजपसन्तुष्टो वाक्प्रियो वामलोचनः व्योमकेशो विधानज्ञो विषभक्षणतत्परः तकाररूपस्तद्रूपः तत्पदार्थस्वरूपकः तटिल्लतासमरुचिः तत्त्वज्ञानप्रबोधकः तत्त्वमस्यादिवाक्यार्थः तपोदानफलप्रदः तत्त्वज्ञस्तत्त्वनिलयः तत्त्ववाच्यस्तपोनिधिः तत्त्वासनस्तत्सवितुर्जपसन्तुष्टमानसः तन्त्रयन्त्रात्मकस्तन्त्री तन्त्रज्ञस्ताण्डवप्रियः तन्त्रीलयविधानज्ञः तन्त्रमार्गप्रदर्शकः तपस्याध्याननिरतस्तपस्वी तापसप्रियः तपोलोकजनस्तुत्यस्तपस्वी जनसेवितः तरुणस्तारणस्तारस्ताराधिपनिभाननः तरुणादित्यसङ्काशस्तप्तकाञ्चनभूषणः तलादिभुवनान्तस्थः तत्त्वमर्थस्वरूपकः ताम्रवक्त्रस्ताम्रचक्षुः ताम्रजिह्वस्तनूदरः तारकासुरविध्वंसी तारकस्तारलोचनः तारानाथकलामौलिः तारानाथसमद्युतिः
तार्क्ष्यकस्तार्क्ष्यविनुतस्त्वष्टा त्रैलोक्यसुन्दरः ताम्बूलपूरितमुखस्तक्षा ताम्राधरस्तनुः तिलाक्षतप्रियस्त्रिस्थः तत्त्वसाक्षी तमोगुणः तुरङ्गवाहनारूढः तुलादानफलप्रदः तुलसीबिल्वनिर्गुण्डी जम्भीरामलकप्रियः तुलामाघस्नानतुष्टः तुष्टातुष्टप्रसादनः तुहिनाचलसङ्काशः तमालकुसुमाकृतिः तुङ्गभद्रातीरवासी तुष्टभक्तेष्टदायकः तोमराध्यायुधधरः तुषाराद्रिसुताप्रियः तोषिताखिलदैत्यौघः त्रिकालज्ञमुनिप्रियः त्रयीमयस्त्रयी वेद्यस्त्रयी वन्द्यस्त्रयी तनुः त्रय्यन्तनिलयस्तत्त्वनिधिस्ताम्रस्तमोपहः त्रिकालपूजनप्रीतः तिलान्नप्रीतमानसः त्रिधामातीक्ष्णपरशुः तीक्ष्णेषुस्तेजसां निधिः त्रिलोकरक्षकस्त्रेतायजनप्रीतमानसः त्रिलोकवासी त्रिगुणो त्रिनेत्रस्त्रिदशाधिपः त्रिवर्गदस्त्रिकालज्ञः तृप्तिदस्तुम्बुरुस्तुतः त्रिविक्रमस्त्रिलोकात्मा त्रिमूर्तिस्त्रिपुरान्तकः त्रिशूलभीषणस्तीव्रस्तीर्थस्तीक्ष्णवरप्रदः रघुस्तुतपदद्वन्द्वो रव्यादिग्रहसंस्तुतः रजताचलशृङ्गाग्रनिलयो रजतप्रभः रथप्रियो रहः पूज्यो रमणीयगुणाकरः रथकारो रथपतिः रथो रत्नकरप्रियः रथोत्सवप्रियो रस्यो रजोगुणविनाशकृत् रत्नडोलोत्सवप्रीतो रणत्किङ्किणिमेखलः रत्नदो राजको रागी रङ्गविद्याविशारदः रत्नपूजनसन्तुष्टो रत्नसानुशरासनः रत्नमण्डलमध्यस्थो रत्नग्रैवेयकुण्डलः रत्नाकरस्तुतो रत्नपीठस्थो रणपण्डितः रत्नाभिषेकसन्तुष्टो रत्नकाञ्चनभूषणः रत्नाङ्गुलीयवलयो राजत्करसरोरुहः रमापतिस्तुतो रम्यो राजमण्डलमध्यगः रमावाणी समाराध्यो राज्यदो रत्नभूषणः रम्बादिसुन्दरी सेव्यो रक्षोः राकिणीप्रियः रविचन्द्राग्निनयनो रत्नमाल्याम्बरप्रियः रविमण्डलमध्यस्थो रविकोटिसमप्रभः राकेन्दुवदनो रात्रिञ्चरप्राणापहारकः राजराजप्रियो रौद्रो रुरुहस्तो रुरुप्रियः राजराजेश्वरो राजपूजितो राज्यवर्धनः रामार्चितपदद्वन्द्वो रावणार्चितविग्रहः राजवश्यकरो राजा राशीकृतजगत्त्रयः राजीवचरणो राजशेखरो रविलोचनः राजीवपुष्पसङ्काशो राजीवाक्षो रणोत्सुकः रात्रिञ्चरजनाध्यक्षो रात्रिञ्चरनिषेवितः राधामाधवसंसेव्यो राधामाधववल्लभः रुक्माङ्गदस्तुतो रुद्रो रजसत्त्वतमोमयः रुद्रमन्त्रजपप्रीतो रुद्रमण्डलसेवितः रुद्राक्षजपसुप्रीतो रुद्रलोकप्रदायकः रुद्राक्षमालाभरणो रुद्राणी प्राणनायकः रुद्राणी पूजनप्रीतो रुद्राक्षमकुटोज्ज्वलः रुरुचर्मपरिधानो रुक्माङ्गदपरिष्कृतः रेपस्वरूपो रुद्रात्मा रुद्राध्यायजपप्रियः रेणुकावरदो रामो रूपहीनो रविस्तुतः रेवानदी तीरवासी रोहिणीपतिवल्लभः रोगेशो रोगशमनो रैदो रक्तबलिप्रियः
रम्बीजजपसन्तुष्टो राजीवकुसुमप्रियः रम्भाफलप्रियो रौद्रदृक् रक्षाकररूपवान् दकाररूपो देवेशो दरस्मेरमुखाम्बुजः दरान्दोलितदीर्घाक्षो द्रोणपुष्पार्चनप्रियः दक्षाराध्यो दक्षकन्यापतिर्दक्षवरप्रदः दक्षिणाराध्यो दक्षिणामूर्तिरूपभृत् दाडिमीबीजरदनो दाडिमीकुसुमप्रियः दान्तो दक्षमकध्वंसी दण्डो दमयिता दमः दारिद्र्यध्वंसको दाता दयालुर्दानवान्तकः दारुकारण्यनिलयो दशदिक्पालपूजितः दाक्षायणी समाराध्यो धनुजारिर्दयानिधिः दिव्यायुधधरो दिव्यमाल्याम्बरविभूषणः दिगम्बरो दानरूपो दूर्वासमुनिपूजितः दिव्यान्तरिक्षगमनो दुराधर्षो दयात्मकः दुग्धाभिषेचनप्रीतो दुःखदोषविवर्जितः दुराचारप्रशमनो दुग्धान्न प्रीतमानसः दुर्लभो दुर्गमो दुर्गो दुःखहन्ता दुरार्तिः दुर्वासा दुष्टभयदो दुर्जयो दुरतिक्रमः दुष्टहन्ता देवसैन्यपतिर्दम्भविवर्जितः दुःखप्रणाशनो दुष्टदूरो दुर्वारवित्तमः दूर्वायुग्मसमाराध्यो दत्तूरकुसुमप्रियः देवगङ्गाजटाजूटो देवताप्राणवल्लभः देवतार्तिप्रशमनो दीनदैन्यविमोचनः देवदेवो दैत्यगुरुः दण्डनाथप्रपूजितः देवभोग्यो देवयोग्यो दीप्तमूर्तिर्दिवस्पतिः देवर्षिवर्यो देवर्षिवन्दितो देवभोगदः देवादिदेवो देवज्ञो दैत्यदर्पनिषूदनः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवासुरतपस्तुष्टो देवासुरवरप्रदः देवासुरेश्वराराध्यो देवान्तकवरप्रदः देवासुरेश्वरो देवो देवासुरमहेश्वरः देवेन्द्ररक्षको दीर्घो देववृन्दनिषेवितः देशकालपरिज्ञाता देशोपद्रवनाशकः दोषाकारकलामौलिः दुर्वारभुजविक्रमः दण्डकारण्यनिलयो दण्डी दण्डप्रसादकः दण्डनीतिर्दुरावासो द्योतो दुर्मतिनाशनः द्वन्द्वातीतो दीर्घदर्शी दानाध्यक्षो दयापरः यकाररूपो यन्त्रात्मा यन्त्राराधनतत्परः यजमानाद्यष्टमूर्तिः यामिनीचरदर्पः यजुर्वेदप्रियो युद्धमर्मज्ञो युद्धकौशलः यत्नसाध्यो यष्टिधरो यजमानप्रियो यजुः यथार्थरूपो युगकृत् युगरूपो युगान्तकृत् यथोक्तफलदो योषापूजनप्रीतमानसः यदृच्छालाभसन्तुष्टो याचकार्तिनिषूदनः यन्त्रासनो यन्त्रमयो यन्त्रमन्त्रस्वरूपकः यमरूपो यामरूपो यमबाधानिवर्तकः यमादियोगनिरतो योगमार्गप्रदर्शकः यवाक्षतार्चनरतो यावचिह्नितपादुकः यक्षराजसखो यज्ञो यक्षेशो यक्षपूजितः यक्षराक्षससंसेव्यो यातु दानवरप्रदः यज्ञगुह्यो यज्ञकर्ता यजमानस्वरूपकः यज्ञान्तकृत्यज्ञपूज्यो यज्ञभुग्यज्ञवाहनः यागप्रियो यानसेव्यो युवा यौवनगर्वितः यातायातादिरहितो यतिधर्मपरायणः यात्राप्रियो यमीयाम्यदण्डपाशनिकृन्तनः यात्राफलप्रदो युक्तो यशस्वी यमुनाप्रियः
यादः पतिर्यज्ञपतिः यतिर्यज्ञपरायणः यादवानां प्रियो योद्धा योद्धाराधनतत्परः यामपूजनसन्तुष्टो योषित्सङ्गविवर्जितः यामिनीपतिसंसेव्यो योगिनीगणसेवितः यायजूको युगावर्तो याञ्छारूपो यथेष्टदः यावौदनप्रीतचित्तो योनिष्ठो यामिनीप्रियः याज्ञवल्क्यप्रियो यज्वा यज्ञेशो यज्ञसाधनः योगमायामयो योगमाया संवृतविग्रहः योगसिद्धो योगिसेव्यो योगानन्दस्वरूपकः योगक्षेमकरो योगक्षेमदाता यशस्करः योगी योगासनाराध्यो योगांगो योगसंग्रहः योगीश्वरेश्वरो योग्यो योगदाता युगंधरः योषित्प्रियो यदुपतिर्योषार्धीकृतविग्रहः यं बीजजपसन्तुष्टो यन्त्रेशो यन्त्रसाधनः यन्त्रमध्यस्थितो यन्त्री योगीश्वरसमाश्रितः उत्तरपीठिका एतत्ते कथितं विष्णो रुद्रनामसहस्रकं श्रवणात् पठनाच्चैव मननाच्च फलप्रदं धर्मार्थकाममोक्षाख्य चतुर्वर्गफलप्रदं विद्याकामीषु विद्यां च लभते नात्र संशयः पुत्रार्थी लभते पुत्रं कन्यार्थी फलमश्नुते विजयार्थी विजयं चैव गृहार्थी गृहमाप्नुयात् पुष्टिं बलं यशो वर्चो दीर्घमायुश्च विन्दते सर्वज्वरविनाशाय एतन्नामसहस्रकं पठित्वा पाठयित्वा च मुच्यते ज्वरपीडनात् परमन्त्रकृतात् दोषात् रक्षतीदं न संशयः सर्वग्रन्थिविनाशाय पठेन्नामसहस्रकं सर्वग्रहविनाशार्थं जपेदेतत्सहस्रकम् अपमृत्युभयं नास्ति अनेकविषनाशनं न हि चोरभयं तस्य मसाहस्रपाठिनः सर्वपुष्पैः समभ्यर्च्य सर्वसिद्धिमवाप्नुयात् त्रिदलैः बिल्वपत्रैश्च अच्छिद्रैः कोमलैः नवैः रुद्रार्पणं यः करोति सर्वदोषात् प्रमुच्यते अष्टम्यां पूर्णिमायां च अमायां च विशेषतः आर्द्रायां च प्रदोषे च सोमवारे गुरोर्दिने यः पठित्वा चार्चनां च कुरुते स च मानवः स सर्वकामान् लभते वाग्यतो नियमी शुचिः सर्वसौभाग्यमाप्नोति क्षेमारोग्यं सुखं परम् चैत्रे दमनकैः पूजा वैशाखे गन्धवारिभिः ज्येष्ठे च त्रिफलैः पक्वैः आषाढे क्षीरमूजनं श्रावण्यां शर्कराभिः स्यात् गुडापूपैश्च भद्रदे अन्नैराश्वयुजे मासि कार्तिक्यां दीपमालया मार्गशीर्षे घृतैः पूजा पौषे चेक्षुरसैरपि हाज्यर्द्रकम्बलैर्माघे फाल्गुणे दधिभिर्भवेत् इत्थं द्वादशमासेषु पूर्णिमायां विशेषतः महेश्वरस्य पूजां च यः कुरुते भक्तिसंयुतः सर्वान् कामानवाप्नोति शिवसायुज्यमाप्नुयात् मंगलानां मंगलं च एतन्नाम सहस्रकं सुरूपं गुणसम्पन्नं कन्या च लभते पतिं दीर्घसौमङ्गल्यमाप्नोति मंगलानां परम्पराम् इति श्री भृंगिरेटि संहितायां शिवविष्णुसंवादे शिवोत्कर्षप्रकरणे श्री रुद्रसहस्रनाम स्तोत्रं सम्पूर्णम्।
Now let us discuss the meaning of Purvapeethika and Phalashruti. Now let us discuss the Purvapeethika. Kailasa Achala Shringagre, in the top of the Mount Kailasa, Ratna Simhasane Sthitam, he is seated in a gemsted throne along with Devi Parvati. Shiva, who is described in the Vedanta Shastra. Such Lord Shiva, seated with Parvati. Once, Kadachit, sometime, Lord Vishnu came to him and with great happiness, Paraya Muda, Tushtava Vividhai Stotraihi, Bhagavantam Umapatim. He praised Lord Shiva, the consort of Uma, with various stotras. Mahadeva, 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 Dayanidhe, Bhavaneva, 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 Gatirmama. O Lord Mahadeva, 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 the treasure of compassion, only you are my recourse. Such statements Lord Vishnu makes, and then he praises that Sashtaropi Prajanam Prabala Bhava Bhayadyam Namasyanti Devaha. Even the creator of various prajas, due to fear for bhava, samsara, worships you. All the gods also worship you. Yaschitte sampravishtopi avahita manasam dhyana yuktatmanam cha lokanam adideva sajayatu bhagavan Shri Bhavani sametaha bibhrana somalekam ahivalaya Ganga Chandrau Kapalam. The great Lord, may he be victorious. Sajayatu, who? Mahadeva. Lokanam Adidevaha, the first and foremost Lord of the multiverse, who is always accompanied by Bhavani. Yaha chitte sampravishtopi avahita manasam dhyana yuktatmanam cha. He who enters the minds of people who contemplate on him. What he looks like, he is adorned with the crescent moon, Somalekha, Ahivalaya Varam, a snake, and Ganga and Chandra and Kapala, skull. So all these he is holding. To such Lord Shiva, I salute Namah Shivaya, Sambhavaya, who is accompanied by Amba, the All Mother, Saganaya, who is accompanied by all the Ganas, Sasunave, who is accompanied by his children, Nandine, who is served by Nandi, Gangaya, who has Ganga with him, Vrishaya, who has the great bull in front of him. Namo Namaha, salutations, salutations. Swarna Asanaya, Saumyaya, Shakti Shula Dharaya cha. He who is seated in the golden throne, and he who is very pleasant looking, he who holds the weapons Shakti and Shula. Namo Dik Karma Vastraya, Ishanaya Namo Namaha. Who is naked, who is the Lord of everyone, my salutations to him. Brahmane Brahmadehaya, Namastat Purushaya cha, Namo Andhaka Vinashaya, Aghoraya Namo Namaha. Salutations to Brahman, who is in the form of Brahma the creator, one who is Tatpurusha, one who has destroyed Andhaka, one who is not fierce. Aghora means one who is not fierce, one who is pleasant. Salutation to the Rudra, who has 5 faces, Panchavaktraya, Rudraya, Vamadevaya, who is the handsome Lord. To you who is adorned with such qualities, I offer my salutations. To you who is the destroyer of all diseases, to you who appeared immediately, Sadhyo Jataya, Te Namaha, salutations to you. Girishaya, who is the Lord of speech, Sudehaya, one who has a beautiful body, Sundaraya, the handsome one, salutations, salutations. To the fierce Lord, who is very fierce by nature, Ugra Swarupaya, Vijayaya, one who is in the form of victory, salutations. Sura Sura Adhipataye,
one who is the lord of both suras, gods, and asuras, demons. Anantaya, the endless, salutations to you, salutations to you. Sukshmaya, to the subtle one who is beyond the senses. Vanhi Hastaya, one who is holding fire on his hand. Vara Khatwanga Dharine, who is holding the great weapon of Khatwanga, skull on top of a staff. That is Khatwanga. Shivottamaya, the greatest form of auspiciousness. Bhargaya, to the Lord who takes away all kinds of sorrows. To the Lord who is the light, the brightness of the sun. Virupakshaya, the Lord who has unsymmetric eyes. That is, the Lord who has 3 eyes instead of 2 eyes. Te namaha, salutation to you. Shantaya, to the calm one. Tamoghnaya, to the destroyer of darkness. Ekanetraya, to the one-eyed Lord, or he who is the eye or the witness of everything. Te namaha, salutation to you. Vedhase, to the Lord who is in the form of Brahma the creator. Vishwarupaya, the Lord who is in the form of world. Eka Rudraya, to the one and only Rudra. Eko Rudraha na dvitiyayatasthe, says Vedas. There is only one Rudra that exists and nothing else apart from him exists. Hence he is Eka Rudra. Salutations to you. Bhaktanukampine, Atyartham, one who is so compassionate to his devotees. Namastestu Trimurtaye, one who is in the form of the divine trinity. Shri Kanthaya, one who bears the poison in his neck. Namastestu Rudranam Shatadharine, one who has hundreds of forms of Rudra. All the hundreds of forms of Rudra are his own form. Panchasyaya, the 5-faced Lord. Shubhasyaya, one who has the auspicious face. Namastestu Shikhandine, one who is in the form of fire. Evam stuto Mahadevaha Praha Gambhiraya Gira. After Lord Vishnu praised so, Mahadeva told or started talking to Vishnu in a bold voice. Kim taveshtam mamapuro vada Vishnu Priyankara. O Vishnu, what is your desire? Tell to me. Express it before me. O one who does what is loved by me, Priyamkara. Ityuktaha Kamalakshastu Shivam Praha Ramapatihi. The lotus-eyed Lord Vishnu, having instructed so by Shiva, though he is the Ramapati, he is the Lord of all wealth, as Lakshmi is the embodiment of all wealth, he asks, because Mahadeva is instructing. That is the bhava of this statement. Lokanam rakshane tavat niyukto bhavata hyaham tadrakshane yatha shakto bhaveyam cha tatha kuru. O Lord, you have appointed me as the protector of the worlds. Lokanam rakshane niyuktaha bhavata, by you. By you I was appointed. Hence, bless me in such a way so that I become powerful for that task. Tad rakshane yatha shakto bhaveyam. I want to be powerful and capable and able to protect all the worlds. You bless me in such a way. Asuranam vadharthaya balam dehi vapushume. Grant my bodies, my manifestations with strength for the purpose of destroying the demons. Rudra nama sahasram cha tadartham vada me prabho. And for this purpose, please teach me the Rudra nama sahasram, the 1000 names of Rudra, so that by chanting that I can attain the strength that is required. Iti samprarthitastena madhavena maheshwaraha provacha Rudra namani tanmahatmyasya sangraham. As Vishnu requested so, Vishnu, the consort of Ma, Lakshmi, requested Maheshwara. Maheshwara started teaching him the names of Rudra along with its prowess, tan mahatmyasya sangrah. He gives the names of Rudra. Ajay kapada hirbudhriyaha tvashtah proktastritiyagaha
विश्वरूपहरश्चैव बहुरूपस्त्र्यम्बकः अपराजितः सप्तमश्च अष्टमश्च वृषाकपिः शम्भुः कपर्दी दशमः रैवत एकादश स्मृतः. Mahadeva starts telling the names of Rudra. Ajaikapat, Ahirbudnyah, Tvashta. Tvashta is the third Rudra. Vishwarupa, Hara, Bahurupa, Triyambaka. Aparajita is the seventh Rudra. Vrishakapihi is the eighth Rudra. Shambhu is the ninth. Kapardi is the 10th. And Raivata is the 11th Rudra. This is the list of Rudras that is given in this text. Ityekadasha Rudranam Namani Katithani Te. These are the names of 11 Rudras. This has been told to you. Jamataramanahūya Shivam Shantam Pinakinam Yajñam Arabdhavan Dakshaha Mam Ekam Cha Satipatim Iti Vijñāya Sakruddhaha Bhagavan Somashekaraha Pralayagni Prabho Rudraha Sahasra Shirasanvitaha Dvisahasra Karo Dhirgaha Sakalayudhapaniman. Now the story of Rudra is being narrated. Once Daksha, the Prajapati, started a yajna without calling his son-in-law Lord Shiva. Jamataram Anahuya. He did not invite and he did not pay the due respects. He did not offer the due share of Rudra. Knowing thus, Mam Ekam, he has only not invited Rudra, he has invited all the other gods and goddesses, though he is the consort of Sati and his own son-in-law. Then the Lord Somashekara, the Lord who is generally pleasant, wearing the crescent moon on his head, became very angry, Sankruddhaha, and he became Pralayagni Prabha. He became radiating and blazing with the fire of the times of dissolutions. He has thousands of hands and thousands of heads, and his arms are so long, Dirgha, and he holds various weapons in his hands. Attahasa karo bhimaha dvisahasrakshi samyutaha. He does a roaring laugh with all his heads. He is so fierce. He has 2000 eyes. Mahogra Narthana Bignaha. He dances the great dance of destruction. Dakshadwaram Nashitavan Tato Devah Palayita. Lord, with fierce dance of Tandava, which can destroy everything, destroyed the sacrifice of Daksha, and all the gods flee to different directions. Ataha Shri Rudradevasya Pujanat Sarvadevataha Pritascha Varadane Yaha Sumukhyascha Bhavanti Taha. Hence, by worship of Rudra, every god is pleased. Every god and goddesses is pleased and they become pleasant faced. Tasmat Tvamapi Devesha Rudram Sampujaya Adhuna. Hence, you also worship Rudra. That Pujanopakaraya Tannamani Vadamite. For the worship of his form, I will tell you his names. Shrunutvam Shraddhayopetaha Tannamani Varanicha. Listen to the names of Rudra with trust and devotion. They are great names. Saying thus, Bhagavan, Deva, Mahadeva, to Vishnu, who is very efficient, Prabha Vishnave, Rudrasya Arambha Mantroyam Pranavah Parkirtitaha. He gives the mantra of Rudra. The first and foremost mantra of Rudra starts with Pranava, Omkara. Tato Namascheti Param. After that, there is Namaha. Then Bhagavate Chatatah Param. After Namaha, there is the word Bhagavate. Rudrayeti tatah paschat mantra krama udiritaha. Then the word Rudraya follows. This is the order of the mantra. It forms Om Namo Bhagavate Rudraya. Pratyaksharam Namashatam Sahasram Kramasho Bhavet. This mantra is made of 10 syllables. For every syllable, there are 100 names. Rudra Namnam Sahasram Cha Upadishya Antardhade Prabhuhu. Thus, initiating Vishnu with
1000 names of Rudra, Lord disappeared. Asya Shri Rudra Sahasranama Stotra Mahamantrasya Bhagavan Mahadeva Rishi Devi Gayatri Chandaha Sarva Samhara Karta Shri Rudro Devata Shrim Bijam Rum Shaktihi Dram Kilakam. For this Sahasranama Stotra Mahamantra, Bhagavan Mahadeva is the seer, Devi Gayatri is the meter, and the all destroyer Sarva Samhara Karta Shri Rudra is the deity. Shrim is the seed mantra, Rum is the power mantra, and Dram is the key mantra. This is chanted for attaining the grace of Rudra. Then the Anganyasa and Karanyasa follows, which is already discussed. Then the Dhyana. Netranam dvisahasra kaif parivritam atyugra charmambaram hemabham girisham sahasra shirasam amuktakeshanvitam ghanta mandita pada padma yugalam nagendra kumbopari tishthantam dvisahasra hastam anisham dhyayami rudram param. How is the Lord? The Lord has 2000 eyes and he is looking fierce with cloths or garments made of skin. Here the skin is very fierce. That means he is wearing the tiger skin and he has a golden hue. Hemabham, Girisham, Sahasra Shirasam. He has 1000 heads and hence 2000 eyes. And his long matted locks of hair are freely flowing. Amukta Keshanvitam. Ghanta Mandita Pada Padma Yugalam. In his lotus feet, he is adorned with bells. Nagendra Kumbhopari. He is standing on top of elephant's head. I meditate upon such Rudra who has 2000 hands. This is the Dhyana. Then the Pancha Puja starts. Lam Prativyatmane Gandham Samarpayami. To the Lord who is in the form of earth, I offer him fragrant paste with the bija lam. Ham Akashatmane Pushpani Samarpayami. I offer flowers to the Lord who is in the form of ether, space, with the bija ham. Yam Vaivatmane Dhupamagrapayami. I offer incense to the Lord who is in the form of air, wind, with the bija yam. Ram Vanyatmane Deepam Darshayami. I show light to the Lord who is in the form of fire. Vam Amritatmane Amritam Nivedayami. I offer edibles in the form of Naivedya to the Lord who is Amrita, the death-stopping elixir. Sam Sarvatmane Sarvopacharan Samarpayami. I offer every kind of upachara offering to the Lord who is everything and everyone with the bija Sam. Thus the Pancha Puja also concludes. Now let us discuss the Phalashruti part of this stotra. This is the Uttarapithika. Etatte kathitam Vishno Rudra Nama Sahasrakam Shravanat Patanat Chaiva Mananat Cha Phalapradam. Thus I have told to you the 1000 names of Rudra, which gives benefit by listening to it, reciting it, or remembering it in mind. Dharmartha Kama Mokshakya Chaturvarga Phalapradam. This bestows upon the devotees Dharma, righteousness, Artha, resources, Kama, desires, and Moksha, liberation, which are the 4 main goals of life. Vidya Kami Suvidyam Cha Labhate Natra Samshayaha. The student who desires for wisdom and knowledge attains knowledge. There is no doubt to it. Putrarthi labhate putram kanyarthi palamashnute. Those who are desirous
for offsprings obtain offsprings, sons and daughters, and who desires for a good wife attains that benefit. Vijayarthi Vijayam chaika griharthi grihamapnuyat. Those who seek victory will attain victory, and those who wish for a house, a home, will get a home. Pushtim balam yasho varcho dirghamayuscha vindate. They also attain nourishment, strength, fame, glow, and a long life. Sarvajvara vinashaya etannama sahasrakam pathitva pathayitva va muchyate jvarapidanat. For pacification or rectification of all kinds of fevers and diseases, one can recite this Sahasranama, Rudra Sahasranama, or one can make another person recite this Sahasranama. Pathayitva means you make another person recite for you and you listen to it and you are liberated from the afflictions and the effects of fever. Paramantra krita doshat rakshati damna samshayaha. This also protects from sorcery and prayers that are done against you. Paramantra means if your enemy is chanting some mantras for your destruction, you will be protected from those kinds of attacks, spells and charms and other things. Sarva granthi vinashaya pathen nama sahasrakam. Sarva graha vinashartham japede tat sahasrakam. Apamrityu bhayam nasti aneka vishanashanam. Nahi chora bhayam tasya nama sahasra patinaha. This can be chanted for destruction of all kinds of granthis, unsolvable problems, and to remove the ill effects of negative forces that try to capture us, like grahas, bhuta graha, preta graha, etc. Different kinds of ghostly beings, and their influences are destroyed. The devotee who chants this Sahasranama will not have the fear of untimely death, apamrityu. And this also destroys all kinds of different kinds of poisons and their effects. And there will not be any fear or danger of robbery to the devotee who recites this 1000 names of Rudra. Sarva pushpai samabhyarchya sarva siddhimavapnuyat. By worshipping Lord Shiva with all different kinds of flowers, one can attain all kinds of accomplishments and benefits. Tridalaihi vilvapatraischa achhidraih komalaihi navaihi rudrarpanam yakkaroti sarvadoshat pramuchyate. One who offers bilva leaves, a bilva which has 3 leaves in it, and the leaves should not be broken or damaged. Those should be soft and new, fresh. Whoever offers such bilva leaves to Rudra, they are freed from all kinds of doshas, sins or graha doshas, etc. Ashtamyam Purnimayam cha Amayam cha Visheshataha Ardrayam cha Pradoshe cha Somavare Gurordine Yaf Pathitva cha Archanam cha Kurute sa cha Manavaha sa Sarvakaman labhate Vagyato Niyami Shuchihi. Whoever worships Lord Rudra in the day of Ashtami, the 8th day of the lunar cycle. This comes once in 15 days in both phases of the lunar cycle. Purnima, the full moon day, Ama, the no moon day, and the day where Ardra Nakshatra is the Nakshatra, and in the time of Pradosha, the evening period before the Sandhya Kala is the Pradosha Kala. On Mondays,
or Thursdays. Somavare Guror Dine. Yaf patitva cha archanam cha kurute. Whoever worships Lord Rudra on these days with this Sahasranama attains all kinds of desires. Sarvan kaman labhate. How should he recite? Vagyataha, by controlling his speech. That is, without speaking unnecessarily, remaining silent and chanting this stotra. Also, following the rules prescribed by the sacred scriptures, niyami, shuchihi, with clean body and mind. Sarva saubhagyam apnoti, kshemaroogyam sukham param, will attain all kinds of fortunes, welfare, health and happiness. And in different months, usage of different flowers for the worship of Shiva is mentioned here. Chaitre damanakaih puja, Vaishake gandhavaribihi, Jyeshthe tu tripalaih pakvaihi, Ashade kshira pujanam, Shravanyam sharkarabhisyat, Gudapupaischa bhadrade, Annair Ashvayuje Masi, Karthikyam Deepamalaya, Margashirshe Ghritaiः Puja, Paushe Chekshurasairapi, Ajyardra Kambalair Maghe, Phalgune Dadibhir Bhavet. These talk about different offerings that can be given in different months of the year to Lord Shiva through this Sahasranama. In Chaitra Masa, the first of the Hindu calendar, one can offer Damanakas to Lord Shiva. And in Vaishaka month, various fragrant pastes mixed with water can be offered. In Jyeshtha Masa, Triphala, 3 kinds of fruits that are ripe, this can be offered. And in the Ashadha Masa, he should be worshipped with milk. And in Shravana, he should be worshipped with jaggery. And by making sweets with jaggery, Kuda Apupa, in Bhadrapada Masa, one can worship Shiva. And with cooked rice, in Ashvayuja Masa, one can worship him. And in Kartika, we can worship him by lighting lamps. And in Margashira Masa, we use ghee to worship him. And in Pausha Masa, we use sugarcane essence. And in Palguna Masa, we use curd. So we can use different offerings in different months. That is, these offerings become main in those respective months, but we generally use all these to worship Lord Shiva throughout the year. Itham dvadashamaseshu purnimayam visheshataha. One who worships Lord Shiva, Lord Rudra, using all these materials throughout the year, or especially during every full moon day, Maheshwarasya pujam yak kurute bhakti samyutaha. Whoever worships Shiva with devotion in this manner, Sarvan kaman avapnoti, Shiva sayujyam apnuyat. Such a person attains all his desires and in the end he reaches Shiva. Mangalanam mangalam cha etannama sahasrakam, surupam guna sampannam kanyachala bhate patim. And this is very auspicious in nature. This Rudra Sahasranama is very auspicious in nature. And the unmarried girls who recite this Sahasranama will attain a very good husband who is handsome and who has very great qualities. Dirgha Saumangalyam apnoti. She will attain Saumangalya. She will have a fulfilled married life for a long time. Mangalanam paramparam. Many auspicious events will happen in her life. Such is the Rudra Sahasranama.